नमो भगवते वासुदेवाय। राजोवाच ततो महाभागवत उद्धवे निर्गते वनं द्वारवत्यां किमकरोद्भगवान् भूतभावनः। ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः प्रेयसीं सर्वनेत्राणां तनुं स कथमत्यजत्। प्रत्याक्रष्टुन्न जनमबला यत्र लग्नं न शेकुः कर्णाविष्टं न सरति ततो यत्सतामात्मलग्नम्। यच्छ्रीर्वाचां जनयति रतिं किन्नु मानं कवीनां दृष्ट्वा जिष्णोर्युधिरथगतं यच्च तत्साम्यमीयुः। ऋषिरुवाच दिवि भुव्यन्तरिक्षे च महोत्पातान् समुत्थितान् दृष्ट्वासीनान् सुधर्मायां कृष्णः प्राह यदूनिदम्। एते घोरा महोत्पाता द्वार्वत्यां यमकेतवः मुहूर्तमपि न स्थेजमत्र नो यदुपुङ्गवाः। स्त्रियो बालाश्च वृद्धाश्च शङ्खोद्धारं व्रजन्त्वितः वयं प्रभासंयास्यामो यत्र प्रत्यक्सरस्वती। तत्राभिषिच्य शुचयवुपोष्य सुसमाहिताः देवताः पूजयिष्यामस्नपनालेपनार्हणैः। ब्राह्मणांस्तु महाभागान् कृतस्वस्त्यजना वयं गोभूहिरण्यवासोभिर्गजाश्वरथवेश्मभिः। विधिरेषह्यरिष्टघ्नो मङ्गलायनमुत्तमम् देवद्विजगवां पूजा भूतेषु परमो भवः। इति सर्वे समाकर्ण्य यदुवृद्धा मधुद्विषः तथेति नौभिरुत्तीर्य प्रभासं प्रययो रथैः। तस्मिन् भगवतादिष्टं यदुदेवेन यादवाः चक्रुः परमया भक्त्या सर्वश्रेयोपबृंहितम्। ततस्तस्मिन् महापानं पपुर्मैरेयकं मधु दिष्टविभ्रंशितधियो यद्रवैर्भ्रश्यते मतिः। महापानाभिमत्तानां वीराणां दृप्तचेतसां कृष्णमायाविमूढानां सङ्घर्षः सुमहानभूत्। युयुधुक्रोधसंरब्धा बेलायामाततायिनः धनुर्भिरसिभिर्भल्लैर्गदाभिस्तोमरर्ष्टिभिः पतत्पताकैरथकुञ्जरादिभिः खरोष्ट्रगोभिर्महिषैर्नरैरपि मिथः समेत्याश्वतरैः सुदुर्मदान्यहञ्छरैर्दद्भिरिव द्विपावने। प्रद्युम्नसाम्बौ युधिरूढमत्सरा वक्रूरभोजावनिरुद्धसात्यकी सुभद्रसङ्ग्रामजितौ सुदारुणौ गदौ सुमित्रासुरथौ समीयतुः। अन्ये च ये वै निषठोल्मुकादयः सहस्रजिच्छतजिद्भानुमुख्याः अन्योन्यमासाद्य मदान्धकारिता जघ्नुर्मुकुन्देन विमोहिता भृशम्। दाशार्हवृष्ण्यन्धकभोजसा त्वता मध्वर्बुदा माथुरशूरसेनाः विसर्जनाः कुकुराः कुन्तयश्च मिथस्ततस्तेऽथ विसृज्य सौहृदम्। पुत्रा अयुध्यन् पितृभिर्भ्रातृभिश्च स्वश्रीयदोहित्रपितृव्यमातुलैः मित्राणि मित्रैः सुहृदः सुहृद्भिर्ज्ञातीं स्त्वहञ्ज्ञातय एव मूढाः। शरेषु क्षीयमाणेषु भज्यमानेषु धन्वसु शस्त्रेषु क्षीयमाणेषु मुष्टिभिर्जह्रुरेरकाः ता वज्रकल्पाह्यभवन् परिघामुष्टिनाभृताः जघ्नुर्द्विषस्तैः कृष्णेन वार्यमाणास्तु तञ्चते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तुं कृतधियो राजन्नापन्ना आततायिनः अथ तावपि संक्रुद्धा बुद्यम्य कुरु नन्दन एरकामुष्टिपरिघौ चरन्तो जघ्नतुर्युधि ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां स्पर्धा क्रोधः क्षयन्निन्येवैणवोऽग्निर्यथावनम्। एवं नष्टेषु सर्वेषु कुलेषु स्वेषु केशवः अवतारितो भुवो भार इति मेनेव शेषितः। रामः समुद्रवेलायां योगमास्थाय पौरुषम्
तत्याजलोकं मानुष्यं संयोज्यात्मानमात्मनि रामनिर्याणमालोक्य भगवान् देवकीसुतः निशसादधरोपस्थे तूष्णीमासाद्य पिप्पलम् बिभ्रच्चतुर्भुजं रूपं भ्राजिष्णुप्रभया स्वया दिशो वितिमिराः कुर्वन् विधूम इव पावकः श्रीवत्साङ्कं घनश्यामं तप्तहाटकवर्चसं कौशेयाम्बरयुग्मेन परिवीतं सुमङ्गलम् सुन्दरस्मितवक्त्राब्जन्नीलकुन्तलमण्डितं पुण्डरीकाभिरामाक्षं स्फुरन्मकरकुण्डलम् कटिसूत्रब्रह्मसूत्रकिरीटकटकाङ्गदैः हारनूपुरमुद्राभिः कौस्तुभेन विराजितम् वनमालापरीताङ्गं मूर्तिमद्भिर्निजायुधैः कृत्वोरौ दक्षिणे पादमासेनं पङ्कजारुणम् मुसलावशेषाय खण्डकृतेषुर्लुब्धकोजरा मृगास्याकारं तच्चरणं विव्याधमृगशङ्कया चतुर्भुजन्तं पुरुषं दृष्ट्वा सकृतगल्बिषः भीतः पपातशिरसा पादयोरसुरद्विषः अजानता कृतमिदं पापेन मधुसूदन क्षन्तुमर्हसि पापस्य उत्तमश्लोकमेनघ यस्यानुस्मरणं नृणामज्ञानध्वान्तनाशनं वदन्ति तस्य ते विष्णो मया साधु कृतं प्रभो तन्माशु जहि वैकुण्ठपाप्मानं मृगलुब्धकं यथा पुनरहन्त्वेवन्न कुर्यां सदतिक्रमम् यस्यात्मयोगरचितन्न विदुर्विरिञ्चो रुद्रादयोऽस्य तनयाः पतयो गिराञ्ये त्वन्मायया पिहितदृष्टय एतदञ्जः किं तस्य ते वयमसद्गतयो गृणीमः श्रीभगवानुवाच मा भैर्जरे त्वमुत्तिष्ठ काम एष कृतो हि मे याहि त्वं मदनुज्ञातः स्वर्गं सुकृतिनां पदम् इत्यादिष्टो भगवता कृष्णेनेच्छाशरीरिणा त्रिः परिक्रम्य तन्नत्वा विमानेन दिवं ययौ दारुकः कृष्णपदवे मन्विच्छन्नधिगम्यताम् वायुं तुलसिकामोदमाघ्रायाभिमुखं ययौ तन्तत्र तिग्मद्युभिरायुधैर्वृतं ह्यश्वत्थमूले कृतकेतनं पतिम् स्नेहप्लुतात्मा निपपादपादयो रथादवप्लुत्य स बाष्पलोचनः अपश्यतस्त्वच्चरणाम्बुजं प्रभो दृष्टिः प्रनष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा निशायामुडुपे प्रनष्टे इति ब्रुवति सूते वैरथो गरुडलाञ्छनः खमुत्पपातराजेन्द्रसाश्वध्वज उदीक्षतः तमन्वगच्छन् दिव्यानि विष्णुप्रहरणानि च तेनातिविस्मितात्मानं सूतमाह जनार्दनः गच्छद्वारवतीं सूतज्ञातीनान्निधनं मिथः सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मुद्दशाम् द्वारकायाञ्चनस्थेयं भवद्भिश्च स्वबन्धुभिः मया त्यक्तां यदुपुरीं समुद्रः प्लावयिष्यति स्वं स्वं परिग्रहं सर्वे आदाय पितरौ च नः अर्जुनेनाविताः सर्व इन्द्रप्रस्थं गमिष्यथा त्वं तु मद्धर्ममास्थाय ज्ञाननिष्ठवुपेक्षकः मन्मायारचनामेतां विज्ञायोपशमं व्रज इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादौ शीर्ष्ण्युपाधाय दुर्मनाः प्रयजौ पुरीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायाम् 11 स्कन्धे 30 सर्वत्र गोविन्दनामसङ्कीर्तनम् गोविन्द गोविन्द।